तदे विष्णोर्यः परमं पदं विष्णोरराटवसि विष्णोः सुरमसि विष्णोर्नत्रे स्तो विष्णोस्यूरसि विष्णोर्ध्रुवमसि ॐ सुजाङ्गं दुर्गरोरेणं दुगन्धं जुगमोहरा कपिलातिरतं युक्तं दुर्गोयं नतिमुख्यरा रूपमाध्यामयामि दीपं दर्शयामि दीपदातवेदो लक्ष्मं नरदं नमः गोविष्णोत्तममावः जीवं भाववः स्थानवोक्षे ददातना महेरणाय चक्षुषे यावशिवतमोरसः तस्य भागयदेहनः जुषदीरिव मातरः तस्मादरङ्घमामवोचक्षयाय जन्मदा आपो जनयदा जनः वृष्णियं भवावाजस्वसङ्घते क्षीरेण स्नपयामि ओमाप्याय स्वसमेधते ईश्वरस्योमवृष्णियं भवावाजस्ना सुरभिनामुखाकरद अण आयोगं चिदारिषत् दग्धा स्नपयामि ॐ दरिद्रावर्णमकारुषं सुरभिनामुखाकरद अण आयोगं चिदारिषत् दग्धा स्नपयामि ॐ दरिद्रावर्णमकारुषं सुरभिनामुखाकरद अण आयोगं चिदारिषत् दग्धा स्नपयामि वामाभोमिष्टामयो भुवः स्थानवोक्षे ददातना महेरणाय चक्षुषे योमशिवतमोरसः तदवातारुतायते मदक्षरन्ति सिन्धवः माध्येन सन्तोषसीः मधुनक्तमुदोषसि मधुनक्ताः मधुस्थौरस्तु नः पिताः मधुमान्नो वनस्पतिर्मधुनागमस्मसूर्यः माध्वीर्गामो बृहस्पतये मधुनाग्मदाभ्यः शर्करया स्नपयामि ॐ स्वादत्वस्वदिग्धाय मने आवभजातवेदो लक्ष्मी मनपगामी यस्या हिरण्यं विन्धेयं गामश्वं पुरुषाणः अश्वपूर्वां रथमस्थाम् अस्तिनादप्रबोधनी श्रियं देवीमुपाह्वये श्रीर्मा देवीर्जुषदा गां सोऽस्मितां हिरण्यप्राकारामात्वां दुरन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णाः सर्वाणि कृतमे गृहान् गन्धद्वारान्दुरादर्शां नित्यपुष्टां गरीषणीं ईश्वरीकं सर्वभूतानां स्वाम्यो बह्वये श्रियं मनसः काममागोतिं वाचः सत्यमसीमहि पशूनां येन प्रजा भूत्वा मयि सम्भवकर्तमां श्रियं वासय मे कुले मातरं पद्ममालिनी आपः सुनन्दश्चक्रामि चक्रीतमसमे गृहे निषदेवी मातरं श्रियं वासय मे कुले आर्द्रां देवदेवोत्तमस्य देवतासार्वभौमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीमदनन्दगरुडविश्वक्सेनादिदिव्यपरिवारपरिवृतस्य किरीटकटकेयूराभरणविभूषितस्य प्रमन्नपारिजातस्य निजावतारस्य स्वर्णगरुडवाहनारूढस्य संजयनगरपुरादिवासी